श्रीगुरुभ्यो नमः। हरिः ओम्। श्री शीतलाष्टकम्। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालाङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामाशात्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं दश्य प्रणश्यति। यस्त्वामुदकमध्ये तु ध्यात्वा सम्पूजयेन्नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः त्वामाहुर्जीवनौषधम्। शीतले तनुजान् रोगान् ऋणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणान् ऋणां त्वदनुध्यानमात्रेण शीतले यान्ति संशयम्। न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते। त्वमेकां शीतले दात्रीं नान्यां पश्यामि देवतां मृणालतन्दुशत्रुषीं नाभिहृन्मध्य संस्थितां। यस्त्वां सञ्चिन्तयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिसमन्वितैः उपसर्गविनाशाय परं स्वाध्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्तभश्चैव करो वैशाखनन्दनः शीतलावागनश्चैव दूर्वाकन्दनिकृन्दनः। एतानि करनामानि शीतलाक्रेतु यः पठेत् तस्य केहेषु शूनां च शीतलार्ङ् न जायते। शीतलाष्टकमेवेतं न तेयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्तियुताय वै। इति श्रीस्कन्दपुराणे शीतलाष्टकं सम्पूर्णम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते।